నేడు పుట్టినరోజు, పెళ్లిరోజు మరియు ఇతర వేడుకలు జరుపుకుంటున్న భక్తుల గోత్రనామాలతో స్వర్ణగిరి శ్రీ వెంకటేశ్వర స్వామివారి సహస్రనామార్చన జరిపించిన ఆలయ అర్చక స్వాములు. మూలకుల గోత్రోద్భవస్య శ్రీగన్నామధేస్య కావ్యానామ్న్యాః శ్రీనాథనామధేస్య నిత్యలక్ష్మీనామ్న్యాః స్వరూపానామ్న్యాః సహకుటుంబానాం సహబాంధవానాం నాగతిర్లగోత్రోద్భవస్య సాం శివరావనామధేస్య సూర్యమాణీనామ్న్యాః काश्यपसगोत्रोद्भवस्य सुनीतानाम्न्याः कवितानाम्न्याः सुरभिकाजोल्नाम्न्याः मुकुन्दनामधेयस्य पवनिपालगोत्रोद्भवस्य कोल्लनागेश्वररावनामधेयस्य कुडालगोत्रोद्भवस्य कोरडिराजवर्धननामधेयस्य नागेश्वरगोत्रोद्भवस्य मुलपराजरावनामधेयस्य पैडिपालगोत्रोद्भवस्य रमेशनामधेयस्य धनभुजगोत्रोद्भवस्य गोपीनाथनामधेयस्य कुङ्कुणोण्डगोत्रोद्भवस्य राजननामधेयस्य अरुन्धतीनाम्न्याः पवनिपालगोत्रोद्भवस्य श्रीनागेश्वररावनामधेयस्य सुन्दरसगोत्रोद्भवस्य कल्याणिनाम्न्याः सहकुटुम्बानां सहबान्धवानां शिरसालगोत्रोद्भवस्य राजगोत्रोद्भवस्य रैचुगर पाण्डुरङ्गनामधेयस्य गर्गगोत्रोद्भवस्य रविकुमारनामधेयस्य अच्युतगोत्रोद्भवस्य उदयगिरिनामधेयस्य मिथुनकुलगोत्रोद्भवस्य श्रीवेणुगोपालनामधेयस्य शारदानाम्न्याः रत्नालगोत्रोद्भवस्य कार्तिकरेड्डिनामधेयस्य बीडीशारेड्डिनाम्न्याः वासवीनाम्न्याः क्लब्ज्ञानशिसार्यं नन्दगोपालनामधेयस्य जानकीनाम्न्याः जगदीश ठाकुर नामधेयस्य सहकुटुम्बानां सहबान्धवानां आलेट्लगोत्रोद्भवस्य दामोदरनामधेयस्य शान्तिनाम्न्याः पेट्टूरिगोत्रोद्भवस्य वेङ्कटशुल नामधेयस्य पद्मजानाम्न्याः कोन्नपल्लिगोत्रोद्भवस्य अजयनामधेयस्य स्फूर्तिनाम्न्याः काश्यपसगोत्रोद्भवस्य वेङ्कटपतञ्जलिनामधेयस्य पद्मजानाम्न्याः काश्यप्रदीपनामधेयस्य अलगनन्दनामधेयायाः आनुशीलगोत्रोद्भवस्य श्रीधरनामधेयस्य शान्तिनाम्न्याः भरद्वाजगोत्रोद्भवस्य चेकोळ्ळगोत्रोद्भवस्य श्रीवासरेड्डिनामधेयस्य अनन्दानाम्न्याः वट्लुट्लगोत्रोद्भवस्य नारायणप्रसादनामधेयस्य स्वरूपराणीनाम्न्याः आभरणगोत्रोद्भवस्य अनन्तरेड्डिनामधेयस्य सुमन लतानाम्न्याः श्रीलकुलगोत्रोद्भवस्य राधाकृष्णरावनामधेयस्य पद्मावतीनाम्न्याः चेङ्गोम्बुळगोत्रोद्भवस्य श्रीनिवासरेड्डिनामधेयस्य अर्चनानाम्न्याः आपुनोळगोत्रोद्भवस्य कृष्णारेड्डिनामधेयस्य चन्द्रकलानाम्न्याः उपनोळगोत्रोद्भवस्य चन्द्रशेखररेड्डिनामधेयस्य सुलोचनवाणीनाम्न्याः मुत्यालगोत्रोद्भवस्य मिठलदासनामधेयस्य बिसानिनाम्न्याः चन्द्रशगोत्रोद्भवस्य ओम प्रकाशनामधेयस्य चन्द्रकनामधेयस्य चन्द्रशगोत्रोद्भवस्य बिञ्जनिनाम्न्याः नन्दोळ्ळगोत्रोद्भवस्य अननीयानाम्न्याः प्रशान्तनामधेयस्य पूजानाम्न्याः कौशिकशगोत्रोद्भवस्य राजेन्द्रनामधेयस्य सुमन नामधेयस्य आशीष नामधेयस्य वटनास गोत्रोद्भवस्य सतीश कुमार नामधेयस्य सुनीता नाम्न्याः प्रशांत नामधेयस्य भारद्वाज गोत्रोद्भवस्य चेरू रमेश नामधेयस्य